समावेश। अभिवादये, अहमस्मि गवीषद् द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य राज्यसभायां चर्चावधौ राष्ट्रपतेः अभिभाषणे प्रदद्यात् उत्तरम्। लोकसभायाम् अद्य समारभेत अर्थसङ्कल्पपत्रपरा चर्चा। निर्वाचनायोगेन गतरात्रौ प्रकाशितं दिल्ली विधानसभा निर्वाचने जातस्य मतदानस्य आङ्किकीयं विवरणं। दिल्ल्यां प्रायः प्रतिशतं 61% मतदानमङ्कितं गतं। परिणामविषयके पूर्वानुमानेषु समवायाः अधिकांशतया भाजपा विजयं प्रदर्शितवन्तः। शनिवासरे मतगणनायाः परं वास्तविकपरिणामाः ज्ञास्यन्ते। जम्मूकश्मीरस्य बारामूला जनपदे सुरक्षाबलैः अवाप्तानि अवैधशस्त्राणि। वृक्षस्य मूलभागे कम्बले आच्छाद्य स्थापितानि आसन् शस्त्राणि। बांग्लादेशे अतिवादिभिः ढाकायां नष्टं कृतं स्वतन्त्र बांग्लादेशस्य निर्मातुः शेख मुजीबुर रहमान इत्यस्य स्मारकम्। अपदस्थया प्रधानमन्त्रिपदासीनया शेख हसीना इत्यनया दृश्यश्रव्यमाध्यमीयेन सम्बोधनेन घटना एषा बांग्लादेशस्य अस्मितायाम् आघातत्वेन ख्यापिता। नागपुरे अद्य भारत इंग्लैंड दलयोः मिथः त्रिस्पर्धासमन्वितायाः एकदिवसीय क्रीडाशृङ्खलायाः प्रथमा स्पर्धा भवेत्। दलनायकः रोहित शर्मा अवदत् यत् जसप्रीत बुमराह इत्यस्य आगामि चैम्पियन्स् ट्रॉफी इत्येतदर्थम् उपलब्धता अधुनापि सन्देहान्विता। अथ वार्ताः विस्तरेण। संसदः अर्थसङ्कल्पसत्रस्य अद्य पञ्चमं दिनमस्ति। अद्यारभ्य लोकसभायाम् एतद्वर्षीये अर्थसङ्कल्पपत्रे सामान्यचर्चा समारभेत। राज्यसभायां राष्ट्रपतेः अभिभाषणम् आलक्ष्य धन्यवादप्रस्तावपरा चर्चा अग्रे वर्धेत। विभिन्नदलीयाः सांसदाः चर्चायां तत्र सहभागं कुर्युः। अनेन सहैव प्रधानमन्त्री अद्य उच्चसदने राज्यसभायां राष्ट्रपतेः अभिभाषणं निध्याय धन्यवादप्रस्तावक्रमे स्वीयं प्रत्युत्तरं प्रस्तुयात्। इतः पूर्वं मंगलवासरे प्रधानमन्त्री लोकसभायां राष्ट्रपतेः धन्यवादप्रस्तावे स्वीयं प्रत्युत्तरम् उपस्थापितवान् आसीत्। लोकसभायाम् अद्य केन्द्रीयमन्त्री श्रीपाद यशो नाइक इत्यसौ विद्युत्क्षेत्रसम्बद्धसमवायपक्षतः परियोजनानां विलम्बनसम्बद्धं निर्मित्याः ऊर्जासम्बद्धस्थायीसमित्याः प्रतिवेदनं सदने प्रस्तुतं कुर्यात्। अवधेयमस्ति यत् उभयोः सदनयोः मुख्यविधायिकार्यैः सहैव सांसदाः प्रश्नकालावधौ विभिन्नमन्त्रालयसम्बद्धान् प्रश्नान् अपि कुर्युः इति। दिल्ली विधानसभायाः 70 आसनेभ्यः ह्यः सायं मतदानं शान्तिपूर्णरीत्या सम्पन्नतां गतम्। निर्वाचनायोगस्य अनुसारं रात्रौ 11:30 यावत् दिल्ल्यां मतदानं प्रायः 61% अंकितं गतम्। उत्तरपूर्वदिल्ल्यां सर्वाधिकं प्रायः 66% मतदानम्, अपि च दक्षिणपूर्वदिल्ल्यां सर्वतः न्यूनं प्रायः 55% अंकितं गतम्। ह्यः येषां प्रमुखनेतॄणां राजनीतिपरः भाग्यनिर्णयः मतदानपेटिकायां सुरक्षितं जातं तेषु आम आदमी पार्टीति दलीयः अरविंद केजरीवालः, आतिशी मनीषः सिसोदिया च, भारतीय जनता पार्टी इति दलस्य प्रवेश वर्मा, विजेंद्र गुप्तः, अरविंद सिंह लवली, रमेश बिदूडी, कांग्रेस दले च देवेंद्र यादवः, संदीप दीक्षितः, अलका लांबा चेति नेतारः प्रामुख्यं भजन्ते। अवधेयास्पदमस्ति यत् दिल्ली विधानसभा निर्वाचने आहत्य 69% प्रत्याशिनः आसन्। अपरतः तमिलनाडोः इरोड ईस्ट इत्यत्र प्रायः 68% उत्तरप्रदेशस्य मिल्कीपुर विधानसभा उपनिर्वाचनाय प्रायः 65% मतदानं पञ्जीकृतं गतम्।
दिल्ली विधानसभायाः सर्वेषु अपि 70 विधानसभासनेषु निर्वाचनं गतदिने सम्पन्नं मतदानं सम्पन्ने सति अनेकाभ्यः सर्वेक्षणसंस्थाभ्यः दिल्ली निर्वाचनमालक्ष्य स्वीयं परिणामसम्बद्धं पूर्वानुमानं प्रकाशितम्। यदि एग्जिट पोल इत्येतानि अर्थात् परिणामसम्बद्धानि पूर्वानुमानानि अवलोकयामः तर्हि दिल्ल्यां भाजपेति दलम् आत्मबलेन एव प्रशासनं संघटेत्। मेट्रैस् इत्यस्य सर्वेक्षणानुसारम् एतस्मिन् निर्वाचने आपदलं 32तः 37 आसनेषु जयम् अवाप्नुयात्। भाजपादलं 35तः 40 आसनानि अथ कांग्रेस दलं 0तः 1 आसनं जयतात् इत्येषा सम्भावना अस्ति। पी मार्क इति सर्वेक्षणसमवायस्य अनुसारेण तावत् भाजपादलं 39तः 49 यावत् आसनानि अधिगच्छेत्। आपदलं 21तः 31 आसनानि विजयतात्। कांग्रेस दलं च 0तः 1 एव आसने सन्तोषं कुर्यात्। पीपल्स पल्स इत्येतस्य समवायस्य विवरणानुसारम् एतस्मिन् निर्वाचने भाजपादलं 51तः 60 यावत्, आपदलं 10 आरभ्य 19 आसनानि यावत्, कांग्रेस दलं च 0 आसनानि प्राप्स्यन्ति। तत्रैव जेवीएस समवायेन अथ पोल डायरी इत्येताभ्यामपि परिणामानुमानानि प्रकाशितानि सन्ति। जम्मूकश्मीरस्य बारामूला जनपदे सुरक्षाबलैः अवैधशस्त्राणि अवाप्तानि सन्ति। वृक्षस्य मूलभागे कम्बले आच्छाद्य एतानि अवैधशस्त्राणि स्थापितानि आसन्। सुरक्षाबलस्य संयुक्तदलेन बोनियार क्षेत्रस्य अंगनपथरी क्षेत्रे अवैधशस्त्राणि एतानि अवाप्तानि। सुरक्षाबलानाम् अनुसारं बारामूला क्षेत्रस्य अरण्येषु बृहन्मात्रायाम् अवैधशस्त्राणि गुप्तरूपेण स्थापितानि सन्ति इति आशङ्क्यते। अवधेयास्पदं वर्तते यत् अन्वीक्षणाभियानं प्रवर्तमानमस्ति अथ च सुरक्षाबलं कामपि अप्रियघटनाम् अवरोद्धुं सन्नद्धम् अस्ति। बांग्लादेशे अतिवादिभिः ढाकायां स्वतंत्र बांग्लादेशस्य निर्मातुः शेख मुजीबुर रहमान इत्यस्य स्मारकं नष्टं कृतम्। अपदस्थया प्रधानमन्त्रिपदासीनया शेख हसीना इत्यनया दृश्यश्रव्यमाध्यमेन एकं सम्बोधनं कृतं। तत्र च अनया घटना एषा बांग्लादेशस्य अस्मितायाम् आघातत्वेन ख्यापिता। सूचनानुसारं स्टूडेंट्स अगेंस्ट डिस्क्रिमिनेशन इत्यस्य संयोजकः हसनत अब्दुल्ला स्वीये सामाजिकसञ्चारपटले बुधवासरे एतस्मिन् विषये उद्घुष्टवान् आसीत्। अरबदेशैः सह भारतस्य सम्बन्धानां सुदृढप्रसङ्गक्रमे विदेशमन्त्रालयः बुधवासरे नवदिल्ल्यां भारतारब विश्वविद्यालयानाम् अध्यक्षीयं सम्मेलनं समायोजयत्। सम्मेलने एतस्मिन् अरबदेशानां प्रतिनिधिभिः सहैव भारतीयविश्वविद्यालयानां प्रतिनिधिभिः अपि सहभागः कृतः। सम्मेलनमिदम् उच्चशिक्षायाः क्षेत्रे विचाराणाम् आदानप्रदानाय एकं महत्त्वपूर्णं मञ्चम् उपस्थापयति। मध्यप्रदेशस्थिते कूनो राष्ट्रीयोद्याने वीरा इत्याख्यया चित्रक्या शावकद्वयाय जन्म प्रदत्तं। मुख्यमंत्री मोहन यादवः एतद्विषये प्रसन्नतां प्रकटयन् अवदत् यत् मध्यप्रदेशस्य धरायां चित्रकाणां संख्या सततं वृद्धिं प्राप्नोति। एतया परियोजनया सम्बद्धान् सर्वाधिकारिणः, चिकित्सकाः अथ सेवाकर्मिणः मुख्यमन्त्रिणा शुभकामनाभिः वर्धापिताः। वसन्तपञ्चम्याः पावने अवसरे आकाशवाण्याः अथ संस्कृतिमन्त्रालयस्य संयुक्ततत्त्वावधाने अप्रतिमशास्त्रीयसङ्गीतशृङ्खलायाः समारम्भः जातः। अस्यां हि श्रृङ्खलायां हरकण्ठ में भारत इत्याख्ये कार्यक्रमे समग्रदेशतः चिताः शास्त्रीयसङ्गीतकलाकाराः स्वप्रतिभायाः प्रदर्शनं कुर्युः। संस्कृतिमन्त्रालयस्य 7 क्षेत्रीयसांस्कृतिककेन्द्रैः सह समन्वयनं कृत्वा समग्रदेशतः आकाशवाण्याः 21 केन्द्राणि शास्त्रीयसङ्गीतपरस्य अस्य कार्यक्रमस्य प्रसारणं कुर्युः। अथ महाकुम्भसम्बद्धाः वार्ताः। प्रधानमंत्री नरेंद्र मोदी ह्यः अर्थात बुधवासरे प्रयागराजं प्राप्य महाकुंभपर्वणि संगमे आस्थामयं पुण्यावगाहनम् अकरोत्।
सर्वादौ असौ अरैलघट्टं प्राप्य उडुपेन सङ्गमकेन्द्रे स्नानं कृतवान्। अर्घ्याचमनादिकं समर्प्य असौ ध्यानं कृतवान्। एतस्मिन् अवधौ प्रधानमन्त्रिणः हस्तयोः रुद्राक्षमाला दृष्टिं गता, यया असौ जपम् अनुष्ठितवान्। नागपुरे अद्य भारत-इंग्लैण्ड-दलयोः मिथः त्रिस्पर्धासमन्वितायाः एकदिवसीयक्रीडाशृङ्खलायाः प्रथमा स्पर्धा नागपुरे अपराह्णे 1:30 समारभेत। दलनायकः रोहित शर्मा एतस्मिन् विषये अवदत् यत् जसप्रीत बुमराह इत्यस्य आगामि चैम्पियन्स् ट्रॉफी इत्येतदर्थम् उपलब्धता अधुनापि सन्देहान्विता अस्ति। अवधेयास्पदमस्ति यत् आगामि चैम्पियन्स् ट्रॉफी इत्येतदर्थं शृङ्खला इयं महत्त्वपूर्णा भवेत्। इंग्लैण्ड् दलं जोस् बट्लर् इत्यस्य नेतृत्वे सन्नद्धमस्ति। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।